नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। अखंडम सच्चिदानंदम वंदेहम योखिलम जगत चरीकर्ति बरीभर्ति संजरी हर्ति लीलया वाक्यकारं वररुचिम भाष्यकारं पतंजलिं पाणिनिं सूत्रकारंच प्रणतोस्मि मुनित्रयम्। जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोः श्रित्वा प्रणमामि मुहुर्मुहुः। नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। श्री लक्ष्मी रमणं नौमि गौरी रमण रूपिणं स्फोट रूपं यतः सर्वं जगदेतद् विवर्तते। नमः सर्वेभ्यः। अद्य अत्र वर्गे सर्वेषाम् आचार्याणां सर्वासाम् आचार्याणां शोधच्छात्राणाम् अन्येषां च छात्राणां हार्दं स्वागतं व्याहरामि। ह्यः अस्माभिः यद्यपि अन्येषां श्लोकानां सामान्येन अर्थः चिन्तितः आसीत्, किन्तु बहुभिः छात्रैः इदं प्रोक्तं यत् एतेषामपि किञ्चित् विस्तरेण विचारः भवतु। तस्मात् तं विषयं पुनः उपस्थापयामि। अपि च केचन सन्देहाः सञ्जाताः आसन्। क्वचित् मया प्रमादः विहितः, तस्यापि प्रमादस्य निराकरणं कर्तव्यमस्ति। यद्यपि श्रूयते कस्यचित् क्लेशः वा? इयं ध्वनिः आगच्छति वा? अन्या ध्वनिः, घण्टानादस्य ध्वनिः नागच्छति महोदय। सा ध्वनिः नागच्छति? न महोदय, नागच्छति। अस्तु, अत्र समीपे मन्दिरम् अस्ति, तत्र अस्मिन् काले तत् पूजा भवति। तस्मात् अहं श्रोतुं शक्नोमि, किन्तु यन्त्रे तथा व्यवस्था अस्ति यत् बहिः यत्किमपि भवति तद् नागच्छति। तस्मात् ते सन्देहाः निराकरणीयाः सन्ति। यद्यपि काटुरी महोदया अथ च आर्या महोदया तस्मिन् विषये उक्तवती, तथापि अहम् अत्र उपस्थापयामि।
अशेष फलदातारम् इति अस्ति। अत्र टीकादौ तथा लिखितं, तस्मात् मम मनसि सः सन्देहः समागतः। अशेष फलदातारम् इत्यत्र समासः ह्यः अस्माभिः प्रदर्शितः आसीत्, स एव अस्ति। अशेषाणि इत्युक्ते सर्वाणि लौकिक पारलौकिक फलानि इति अशेष फलानि, तेषां दाता अशेष फलदाता, तम अशेष फलदातारम् इति विग्रहः अस्ति। अत्र यः दात्री शब्दः अस्ति सः तृण्णन्तः इति एकस्यां टीकायां दर्शितं, तृजन्तः इति अन्यस्यां टीकायां दर्शितम् अस्ति। तत्र काचित् निरञ्जनी व्याख्या अस्ति। वैयाकरण सिद्धांत भूषणस्य निरञ्जनी व्याख्या अस्ति। तत्र अयं शब्दः तृण्णन्तः इति स्वीकृत्य अयं प्रश्नः कृतः। यदि दात्री शब्दः तृण्णन्तः, तर्हि केन सूत्रेण तृण् प्रत्ययः? तर्हि तृण् इत्येव सूत्रमस्ति। तस्य अर्थः अस्ति सर्वधातुभ्यः तृण् प्रत्ययो भवति तच्छीलादिषु कर्तृषु। अर्थात सामान्येन एवं वक्तुं शक्नुमः, सर्वेभ्यः धातुभ्यः कर्तरी अर्थे तृण् प्रत्ययः अनेन सूत्रेण विधीयते। तत्र ताच्छील्यादिकं भवेत्। ताच्छील्यस्य अत्र उदाहरणं दत्तमस्ति, कर्ता कटान् इति। कटान् कर्ता इत्यत्र यः कर्तृ शब्दः अस्ति सः तृण् प्रत्ययान्तः अस्ति। अनेनैव सूत्रेण अत्र तृण् प्रत्ययः अस्ति। अत्र डबुल् तृचौ इत्यनेन तृच् प्रत्ययः नास्ति। तस्मात् कर्ता अयं शब्दः तृण्णन्तः अस्ति। पुनः कटः अत्र कर्म अस्ति, अतः कर्तृकर्मणोः कृति इति सूत्रेण अत्र षष्ठी प्राप्ता विद्यते, किंतु न लोकाव्यय निष्ठा खलर्थ त्रिनाम इति सूत्रेण षष्ठ्याः निषेधः भवति। अतः कर्मणि द्वितीया इति सूत्रेण अनविहिते कर्तरि अत्र द्वितीया विभक्तिः भवति। तेन कटान् कर्ता इति प्रयोगः अत्र भवति। यदि अत्र कर्तृ शब्दः तृजन्तः स्यात् तर्हि कटानां कर्ता इति प्रयोगः भवेत्। यथा अपां सृष्टा जगतः कर्ता इति प्रयोगः भवति। कर्तृकर्मणोः कृति इत्यस्मिन् सूत्रे जगतः कर्ता इति प्रयोगः प्रदत्तः अस्ति। एवं च अत्र यदि अशेष फलदातारम् इत्यत्र दात्री शब्दः तृण्णन्तः अस्ति, कुतः? ईश्वरस्य तथा स्वभावः अस्ति। तस्मात् ताच्छील्ये कर्तरि अत्र तृण् प्रत्ययः अस्ति इति भावम् अंगीकृत्य टीकाकृद्भिः अत्र दात्री शब्दः तृण्णन्तः इति अंगीकृतम्। एवं च यदि दात्री शब्दः तृण्णन्तः अस्ति तर्हि तद्योगे अत्र षष्ठी नैव संभवति। यथा कर्ता कटान् इत्यत्र षष्ठी नास्ति, तथैव अशेष फलानां दाता इत्यत्रापि षष्ठी नैव भवितुम् अर्हति। तस्मात् अशेष फलानां दाता इति विग्रहः अस्माभिः उच्यते, तत् कथम् इति प्रश्नः अस्ति। तदा
निरंजनी व्याख्या कृद्भिः अत्र समाधानं दत्तं। न च न लोकाव्ययेति षष्ठी निषेधः तर्हि न निषेधः। कुतः? कारक षष्ठ्याः एव तेन निषेधात् प्रकृते च शेष षष्ठी सत्वात्। न लोकाव्यय निष्ठा खलर्थ त्रिनाम इदं निषेध सूत्रमस्ति। कस्य निषेधः क्रियते? तर्हि कर्तृ कर्मणोः कृति इत्यस्य निषेधः अस्ति अयम्। एवं च कर्तृ कर्मणोः कृति इत्यनेन या षष्ठी प्राप्ता भवति तस्याः निषेधः अनेन सूत्रेण क्रियते, न तो संबंधे या षष्ठी भवति तस्याः निषेधः अनेन सूत्रेण न क्रियते। अशेष फलानां दाता इत्यत्र तु कर्मणः शेषत्वेन विवक्षायां शेष षष्ठी यत्र विद्यते, अतः अत्र न लोकाव्यय निष्ठा खलर्थ त्रीणाम इति सूत्रम न प्रवर्तते, अतः अत्र षष्ठी अस्ति। एवं च अशेष फलानां दाता इत्यत्र अनन्तरं षष्ठी समासः भवति इति निरंजनी व्याख्या कर्तुः मतमस्ति। इदं मतं प्रभा व्याख्यायाम् अपि दर्शितमस्ति, पुनः काशिका व्याख्यायाम् अपि इदं मतं दर्शितमस्ति। अत्र दीपिका व्याख्यायां भिन्नं लिखितम्। उभयं पठित्वा ह्यः मम सन्देहः सञ्जातः। दीपिका व्याख्यानुसारम् अत्र दातृशब्दः तृजन्तः अस्ति। अत्र णबुल् तृचौ इति सूत्रेण तृच् प्रत्ययः अस्ति। तस्य सूत्रस्य अर्थः अस्ति सर्वधातुभ्यः णबुल् तृचौ प्रत्ययौ भवतः। उदाहरणमस्ति कारकः कर्ता। तस्मात् अत्र यदा तृच् प्रत्ययः अङ्गीक्रियते तदा अशेष फलानां दाता इति प्रयोगे कर्तृकर्मणोः कृति इत्यनेन कर्मणि षष्ठी विद्यते। अत्र निषेधस्य अवसरः नास्ति। तस्मात् अत्र अशेष फलानां दाता इत्यत्र कर्मणि षष्ठी विभक्तिः अस्ति। किन्तु तथा अंगीक्रियते चेत् अपरः क्लेशः अस्ति। कुतः? त्रजकाभ्यां कर्तरि इति सूत्रेण अत्र षष्ठी इति सूत्रेण समासः प्राप्तः अस्ति। तस्य त्रजकाभ्यां कर्तरि इति सूत्रेण निषेधः प्राप्तः अस्ति। तस्मात् तत्र षष्ठी समासः भवितुं नार्हति इति प्रश्नः। तदा एभिः उक्तमस्ति षष्ठी निषेध प्रकरणं यदस्ति तद अनित्यमस्ति। अनित्यत्वात् अत्र त्रजकाभ्यां कर्तरि इति सूत्रेण अत्र समासस्य निषेधः न भवति, अतः समासः भवत्येव। अथवा अत्रापि तृजन्त पक्षे अपि शेष षष्ठी एव विद्यते, ततश्च अत्र समास निषेधस्य प्राप्तिः एव नास्ति। यतोहि त्रजकाभ्यां कर्तरि इति सूत्रेण कारक षष्ठ्याः एव निषेधः भवति, शेष षष्ठ्याः निषेधः न भवति। शेष षष्ठ्याः इत्युक्ते यत्र शेषे षष्ठी अस्ति तदन्तस्य सुबन्तस्य तृजन्तेन साकम् अक प्रत्ययान्तेन साकं यः समासः भवति तस्य निषेधः न भवति। कारके यदि षष्ठी अस्ति चेत् तस्याः निषेधः भवति इति एवं दीपिका व्याख्यायाम् अस्ति। तर्हि उभयथापि क्लेशः अस्ति। यदि तृणन्तः अस्ति तर्हि कर्मणि षष्ठी भवितुं नार्हति, तदा शेषे षष्ठी वक्तव्या। यदि त्रजन्तः अस्ति तदा कर्मणि षष्ठी तु संभवति, किन्तु तदा समासः न संभवति। अतः
उभयत्रापि क्लेशः अस्ति, उभयोः क्लेशयोः समानमेव समाधानमस्ति। शेषे षष्ठी अस्ति, शेषष्ठ्याः निषेधः न भवति, पुनः शेषष्ठ्यन्तेन साकं समासस्यापि निषेधः नास्ति। अतः अशेष फलदातारम् इत्यत्र अशेष फलानाम् इति शेषष्ठ्यन्तस्य, दात्री इति तृजन्तेन साकं तृणन्तेन साकं वा षष्ठी तत्पुरुषः समासः अस्ति इति उभयोः टीकाकारयोः मतम् अस्ति। इदम् अस्ति। अत्र द्वयोः सूत्रयोः व्याख्याने कश्चित् प्रश्नः आसीत्। पीतम्बेरा शृणोति वा? आं महोदय, शृणोमि। तर्हि अत्र त्रजकाभ्यां कर्तरी इति सूत्रमस्ति। अत्र षष्ठी इति अनुवर्तते, पुनः न निर्धारणे इत्यस्मात् न इति पदमपि आगच्छति। कर्तरी इति कस्य विशेषणं? तर्हि काशिकाकृद्भिः प्रोक्तं षष्ठी इत्यस्य विशेषणम् अस्ति। ततश्च कः अर्थः त्रजकाभ्यां कर्तरी इत्यस्य? तर्हि काशिकाकृद्भिः एवं प्रोक्तं कर्तरी या षष्ठी सा त्रचा अकेन च सह न समस्यते। उदाहरणं भवतः शायिका, भवतः आसिका, भवतः अग्रगामिका इति उदाहरणम् अस्ति। अस्य अभिप्रायः कर्तरी या षष्ठी तदन्तस्य सुबन्तस्य त्रजन्त प्रकृतिक सुबन्तेन सह अक प्रत्ययान्त प्रकृतिक सुबन्तेन सह समासः न भवति। उदाहरणमस्ति भवतः सायिका। सायिका इत्यत्र कर्तरी अर्थे डबुल प्रत्ययः नास्ति। शायिका इत्यत्र भावे अर्थे डबुल प्रत्ययः अस्ति। धात्वर्थ निर्देशे डबुल प्रत्ययः अस्ति। तस्मात् सायिका इत्यस्य शयनम् इत्यर्थः। भवतः इत्यत्र तस्मात् शयनम् इत्यर्थः अस्ति। एवं च अत्र भावः अभिहितः अस्ति, कर्ता अनभिहितः अस्ति। अतः भवतः इत्यत्र भवच्छब्दात् या षष्ठी सा कर्तृकर्मणोः कृति इति सूत्रेण कर्तरी विद्यते। एवं च भवतः सायिका इत्यत्र भवतः इति कर्तृ षष्ठ्यन्तं पदमस्ति। सायिका इति अक प्रत्ययान्त प्रकृतिकं सुबन्तम् अस्ति। एवं च षष्ठी इति सूत्रेण भवतः इत्यस्य शायिका इत्यनेन सह समासः प्राप्तः अस्ति। तस्य समासस्य त्रजकाभ्यां कर्तरी इति सूत्रेण निषेधः भवति। अतः अत्र समासः न भवति। तथैव भवतः आसिका पुनः भवतः अग्रगामिका इत्यादौ अपि बोध्यम्। किंतु यदा काशिकानुसारम् अस्य सूत्रस्य वयं यदा अर्थं पश्यामः तदा अत्र त्रजन्तस्य उदाहरणं नैव संभवति। कुतः? तृच प्रत्ययः सर्वदा कर्तरी एव भवति। एवं च तृच प्रत्ययेन सर्वदा कर्ता अविहितः भविष्यति। ततश्च त्रजन्त योगे कदापि कर्तरी षष्ठी भवितुं नार्हति। यतोहि कर्तृकर्मणोः कृति इत्यस्मिन् सूत्रे अनभिहिते इति अधिकारः अस्ति। अतः कर्तृकर्मणोः कृति इति सूत्रेण अनभिहिते कर्तरी, अनभिहिते
कर्मणि च षष्ठी विभक्ति विधीयते। तृजंत योगे सर्वदा कर्ता अविहितः एव भवति, अतः तृच प्रत्ययान्त योगे कर्तरि षष्ठी नैव संभवति। अतः तृजन्तस्य उदाहरणं काशिकाकृद्भिः अत्र नैव प्रदत्तम्। तर्हि अत्र तृज ग्रहणं किमर्थं? तर्हि तैः उक्तमस्ति उत्तरार्थं। टीकायां न्यासे पदमंजर्यां च इदम् उक्तमस्ति। तृजकाभ्यां कर्तरि इत्यत्र तृच इत्यस्य अस्मिन् सूत्रे किमपि प्रयोजनं नास्ति। कर्तरि च इत्यत्र अनुवृत्तये तृज ग्रहणम् अस्ति इति काशिकाकाराणाम् अभिप्रायः अस्ति तृजकाभ्यां कर्तरि इति सूत्र विषये। एवं च यदि तृजकाभ्यां कर्तरि इति सूत्रस्य काशिकाकृन्मतं यदि वयं स्वीकुर्मः तदा अशेष फलानां दाता इत्यत्र तृजकाभ्यां कर्तरि इति सूत्रेण समासस्य निषेधः न प्राप्तः। यतोहि अशेष फलानां दाता इत्यत्र अशेष फलानां इत्यत्र या षष्ठी अस्ति सा कर्तरि नास्ति अपितु कर्मणि विद्यते। अतः अत्र षष्ठी कर्तरि षष्ठी नास्ति। एवं च तृजकाभ्यां कर्तरि इति सूत्रेण तु कर्तरि या षष्ठी अस्ति तदन्तस्य सुबन्तस्य एव अक प्रत्ययान्तेन साकम् अथवा तृच प्रत्ययान्तेन साकं समासस्य निषेधः क्रियते। अशेष फलानाम् इत्यत्र तु कर्तरि षष्ठी नास्ति अपितु कर्मणि षष्ठी अस्ति। तस्मात् तृजकाभ्यां कर्तरि इत्यनेन निषेधः न प्राप्तः। तर्हि केन प्राप्तः? तर्हि कर्तरि च इति सूत्रेण निषेधः प्राप्तः अस्ति। कर्तरि च इत्यत्र कर्तरि तृजकाभ्याम् इत्यतः तृजकाभ्याम् इति अनुवर्तते। अत्र कर्तरि तृजकयोः विशेषणम् अस्ति। ततश्च तैः अर्थः कृतः कर्तरि यौ तृजकौ ताभ्यां सह षष्ठी न समस्यते। अर्थात कर्तरि तृच प्रत्ययान्त प्रकृतिकेन सुबन्तेन सह कर्त्रक प्रत्ययान्त प्रकृतिकेन सुबन्तेन सह षष्ठ्यन्तस्य सुबन्तस्य समासः न भवति इति कर्तरि च इति सूत्रस्य अर्थः अस्ति। उदाहरणमस्ति अपां स्रष्टा इति। अपां स्रष्टा इत्यत्र स्रष्टृ शब्दः अस्ति। अत्र च ळबुल् तृचौ इत्यनेन कर्तरि तृच प्रत्ययः अस्ति। तस्मात् स्रष्टा इदं कर्तृ तृच प्रत्ययान्त प्रकृतिकं प्रथमान्तं सुबन्तम् अस्ति। तद्योगे अपाम् इत्यत्र या षष्ठी अस्ति सा कर्तृकर्मणोः कृति इत्यनेन कर्मणि विद्यते। यतोहि कर्म अत्र अनविहितम् अस्ति, अतः अनविहिते कर्मणि अत्र षष्ठी अस्ति। एवं च अपां स्रष्टा इत्यत्र षष्ठी इति सूत्रेण समासः प्राप्तः अस्ति, किन्तु कर्तरि च इत्यनेन समासस्य निषेधः भवति। तथैव वज्रस्य भर्ता इत्यत्रापि समासस्य निषेधः भवति। अक प्रत्ययान्तस्य उदाहरणमस्ति ओदनस्य भोजकः। भोजकः इत्यत्र ळबुल् तृचौ इति सूत्रेण कर्तरि ळबुल् प्रत्ययः अस्ति। अन्यां प्रक्रियां विधाय भोजकः इति प्रयोगः भवति। पुनः ओदनस्य इत्यत्र अनभिहिते कर्मणि षष्ठी अस्ति। ततश्च ओदनस्य इति षष्ठ्यन्तस्य सुबन्तस्य भोजकः इति सुबन्तेन सह षष्ठी इति सूत्रेण समासः प्राप्तः,
किन्तु कर्तरी च इत्यनेन निषेधः भवति। यतोहि भोजकः इदं कर्तरी अक प्रत्ययान्त प्रकृतिकं सुबन्तम् अस्ति, पुनः ओदनस्य इति च षष्ठ्यन्तं सुबन्तम् अस्ति। तस्मात् कर्तरी च इत्यनेन अत्र समासस्य निषेधः भवति। ततश्च अशेषफलानां दाता इत्यत्रापि यदा अयं त्रिजन्तः शब्दः अस्ति तदा काशिकाकारानुसारं कर्तरी च इति सूत्रेण समासस्य निषेधः प्राप्तः अस्ति। तर्हि कथं समासः? तर्हि इदं सूत्रम् अनित्यम् अस्ति इति कृत्वा समासः भवति, अथवा अत्र कर्मणः शेषत्वेन विवक्षायाम् अत्र शेषषष्ठी अस्ति, अतः निषेधस्य प्राप्तिः एव नास्ति इति वक्तव्यम् इति काशिकाकारानुसारं वक्तव्यम्। पीतम्बेरा अवगतम्? आम आचार्य अवगतम्। अन्ये विद्वांसः सन्ति, तैः इदं पक्ष अयं पक्षः एवमेव अस्ति इति अङ्गीकृतम्, अथवा कश्चित् प्रश्नः अस्ति? काटुरी महोदया नास्ति संशयः आचार्य। एवं संशयः नास्ति आचार्य। सिद्धांत कौमुद्याम् एवं प्रोक्तमस्ति। त्रजकाभ्यां कर्तरी इत्यत्र कर्तरी इति त्रजकयोः विशेषणम् अस्ति। उच्यताम्? कः वदति? आचार्यपाद अहं उच्यताम् उच्यताम्। हाँ उच्यताम्। यदि वयं उदन भोजक इति समासं कुर्मः तर्हि किम् अत्र दोषः भविष्यति? न, दोषः नास्ति, किन्तु तत्र शेषे षष्ठी इति वक्तव्यम्, कर्मणि षष्ठी इति न वक्तव्यम्। अस्तु अस्तु, अन्यः भेदः नास्ति। सिद्धांत कौमुद्यां तु एवं प्रोक्तमस्ति, कर्तरी त्रजकाभ्यां कर्तरी इत्यत्र कर्तरी इति त्रजकयोः विशेषणम् अस्ति। ततश्च तैः अर्थः कृतः कर्तर्थ त्रजकाभ्यां षष्ठ्या न समासः। उदाहरणम् अपां स्रष्टा, वज्रस्य भर्ता, ओदनस्य पाचकः इति। एवं च सिद्धांत कौमुद्यनुसारं त्रजकाभ्यां कर्तरी इति सूत्रस्य अर्थः वक्तव्यः। षष्ठ्यन्तं सुबन्तं कर्तरी त्रच प्रत्ययान्त प्रकृतिकेन कर्तरी अक प्रत्ययान्त प्रकृतिकेन सुबन्तेन सह न समस्यते। उदाहरणम् अपां स्रष्टा इति दत्तं, वज्रस्य भर्ता इति दत्तम्, ओदनस्य पाचकः इति दत्तम्। तर्हि पश्यन्तु, काशिकायां यानि उदाहरणानि कर्तरी च इति सूत्रस्य सन्ति, तानि उदाहरणानि सिद्धांत कौमुद्यां त्रजकाभ्यां कर्तरी इति सूत्रस्य सन्ति। पुनः कर्तरी च इत्यत्र कर्तरी इदं षष्ठ्याः विशेषणम् अस्ति। पुनः त्रजकाभ्यां कर्तरी इत्यस्मात् त्रच इति नानुवर्तते, अक इत्यस्यैव अत्र अनुवृत्तिः भवति। ततश्च कर्तरी च इति सूत्रस्य भट्टोजी दीक्षितानुसारम् अर्थः भवति कर्तरी षष्ठ्यन्तं सुबन्तम् अक प्रत्ययान्त प्रकृतिकेन सुबन्तेन सह न समस्यते। उदाहरणमस्ति भवतः सायिका इति।
तर्हि अयं पक्षः अस्ति उभयोः आचार्ययोः भिन्नः भिन्नः। अत्र सिद्धांत कौमुद्यनुसारम् अशेष फलानां दाता इत्यत्र यदि षष्ठी अस्ति, कर्तृकर्मणोः कृति इत्यनेन कर्मणि यदि षष्ठी अस्ति, तदा त्रजकाभ्यां कर्तरि इति सूत्रेण निषेधः प्राप्तः अस्ति। तर्हि कथं समाधानं कर्तव्यम्? इदं सूत्रम् अनित्यम् इत्युक्त्वा वा समाधानं कर्तव्यम्, अथवा अत्र शेषषष्ठी अस्ति तदा निषेधस्य प्राप्तिः एव नास्ति इति वा वक्तव्यम्। उभयोः आचार्ययोः मतम् अस्ति, किन्तु यदि वयं चिन्तयामः तर्हि त्रजकाभ्यां कर्तरि इत्यत्र कर्तरि इति यदि षष्ठ्याः विशेषणम् इति उच्यते चेत् त्रजग्रहणं तस्मिन् सूत्रे व्यर्थं भवति। अतः श्रुतानुमितयोः श्रुतसम्बन्धः वलीयान् इति न्यायानुसारं कर्तरि इति त्रजकयोः एव विशेषणम् इति उच्यते चेत् उभयोः त्रजकयोः ग्रहणम् अपि तत्र सार्थकं भवति। पुनः कर्तरि च इत्यत्र अक इत्यस्यैव अनुवृत्तिः अस्माभिः क्रियते। काशिकाकारानुसारं स्वीकुर्मः चेत् तत्र त्रजग्रहणस्य अनर्थक्यम् आगच्छति। पुनः उत्तरसूत्रे अनुवृत्त्यर्थम् इति वक्तव्यं भवति। तस्मात् भट्टोजी दीक्षित मतम् एव वरम् इति मद्दृष्ट्या प्रतिभाति। काशिकाकाराणां मतम् अत्र किञ्चित् तथा युक्तियुक्तं नास्ति इति ग्रंथं दृष्ट्वा वक्तुं शक्यते। अत्र काचित् आर्या महोदया आसीत्, सा अस्ति वा? आम् आचार्यः, नमस्कारः। तर्हि एवं मतम् अस्ति। एवम् अत्र कर्तरि च इति कर्तरि षष्ठ्या अकेन न समासः इति उच्यते। तर्हि कर्मणि षष्ठ्या अकेन समासः भवितुम् अर्हति वा? अवश्यं भवितुम् अर्हति। न तदा अकेन कर्मणि षष्ठ्या समासः न भविष्यति, तदा त्रजकाभ्यां कर्तरि इत्यनेन निषेधः भविष्यति। ओदनस्य पाचकः। तदेव मम आशयः आसीत्, भिन्नं भिन्नं तर्हि सूत्रं किमर्थम् इति। न ओदनस्य पाचकः भवतः सायिका। ओदनस्य पाचकः इत्यत्र कर्तरि अक अस्ति, भवतः सायिका इत्यत्र भावे अक प्रत्ययः अस्ति। एवं पुनः भवतः इत्यत्र कर्तरि षष्ठी अस्ति, ओदनस्य इत्यत्र च कर्मणि षष्ठी अस्ति। अतः उभयोः सूत्रयोः सार्थक्यं तु अस्ति, भेदः अस्ति। तर्हि अधुना अयं प्रश्नः भवति, यदि समासः प्राप्तः, तस्य निषेधः प्राप्तः, किन्तु अस्माभिः प्रकारान्तरेण समासः तु साधितः एव अस्ति, तर्हि निषेधसूत्राणाम् अनर्थक्यम् आगच्छति इति प्रश्नः भवति। तदा सर्वदर्शनसंग्रहे अस्मिन् विषये एकम् इदं पद्यं प्रदत्तम् अस्ति। तत्र वर्धमानाचार्यैः इदम् उक्तम् अस्ति। लौकिकव्यवहारेषु यथेष्टं चेष्टतां जनः, वैदिकेषु तु मार्गेषु विशेषोक्तिः प्रवर्तताम् इति पाणिनिसूत्राणाम् अर्थवत्वम् असौ यतः जनिकर्तुरिति ब्रूते तत्प्रयोजक इत्यपि।
एतेन पाणिनिसूत्राणाम् अनर्थक्यम् आगच्छति इति न वक्तव्यम्। लौकिकेषु प्रयोगेषु तु अस्माभिः व्यत्ययः कर्तुं शक्यते, किन्तु वैदिकेषु प्रयोगेषु व्यत्ययः न भवति। अतः वैदिकेषु प्रयोगेषु निषेधसूत्राणां सार्थक्यम् अस्ति, अतः एतेषाम् अनर्थक्यं नास्ति। लौकिकेषु प्रयोगेषु तु प्रकारान्तरेण समासः भवत्येव, इदं च आचार्येण स्वयमेव दर्शितम्। जनिकर्तुः प्रकृतिः इति सूत्रमस्ति। जनिकर्तुः इत्यत्र जनेः कर्ता इति विग्रहः अस्ति। अत्र त्रिजन्तः कर्तृशब्दः अस्ति। जनेः इदं षष्ठ्यन्तम् अस्ति, अतः अत्र जनेः कर्ता इति विग्रहे यदि जनेः इत्यत्र कर्मणि षष्ठी अस्ति इति स्वीकुर्मः, ततश्च अपां स्रष्टा इतिवत् समासः भवितुं नार्हति, तथापि आचार्येण समासः विहितः। तर्हि कथं? तर्हि संबंधे षष्ठी अस्ति इति वा वक्तव्यं, शेष षष्ठी अथवा समास निषेध सूत्रम अनित्यम अस्ति इति वा वक्तव्यं। तथैव तत्प्रयोजको हेतुश्च इति सूत्रम आचार्येण कृतमस्ति। अत्र तस्य प्रयोजकः इति विग्रहः अस्ति। प्रयोजकः इति शब्दः अक प्रत्ययान्तः अस्ति, अतः अत्रापि समासः न संभवति, तथापि आचार्येण समासः कृतः अस्ति। अतः निषेध सूत्राणां सार्थक्यं वैदिकेषु प्रयोगेषु भवति, अतः सूत्राणाम् अनर्थक्यमपि नास्ति। पुनः अशेष फलदातारम् एवं भूतानां प्रयोगाणामपि साधुत्वं भवति, किन्तु प्रतिपादनस्य प्रक्रिया काचित् भिन्ना अस्ति इति। एवं अशेष फलदातारम् इति अस्ति। सर्वैः इदम् अवगतं, ये छात्राः सन्ति, आचार्य कक्षायाः छात्राः सन्ति अथवा शास्त्री कक्षायाः छात्राः सन्ति, तैः इदं ज्ञातम्। सौरभः, हाँ उच्यताम् उच्यताम्, कः वदति? अहं शिवकुमारी वदामि। उच्यताम् उच्यताम्। तत्र व्यत्ययः वा बाहुल्यं वा वैदिकेषु अपि प्रयोगेषु अस्माभिः आश्रियते एव खलु। तथा सूत्रेषु अपि आर्षत्वात् सौत्रत्वात् इति कृत्वा अवश्यं सूत्रेषु वयं कर्तुं शक्नुमः। वयं जनीकर्तुः इत्यत्र तर्हि आर्षत्वात् तद् तद् वस्तुतः भवतीभिः तत्र तत्र मम अभिप्रायः। उच्यताम् उच्यताम्। अतः यत् सर्वदर्शनसंग्रहे प्रतिपादितं वेदे अपि नाम निषेधसूत्राणां प्रवृत्तिः इति, वस्तुतः वेदे दृष्टानुविधिः इति खलु अस्माभिः भाष्यादिषु अधीयते। तथा अतः लोके नास्ति चेत् वेदे अस्ति इति कथने कथं संगतिः इति मम संशयः। महोदय, यद्यपि दृष्टस्यैव तत्र शास्त्रेण समर्थनं तावन् एव अभिप्रायः अस्ति। एवम् आचार्य, अतः स्थितस्य गतिः चिन्तनीया, लोके वा भवतु वेदे वा यत्र क्वापि। वैदिकस्य प्रयोगस्य शास्त्रेण समर्थनं कृतम् इदमेव। एवम् आचार्य। भवाब्धि तरणेतरिम्, अत्र भवः एव अवधिः इति भवाब्धिः, मयूरव्यंसकादयश्च इत्यनेन अत्र समासः अस्ति। अथवा भवः अब्धिः इव इति अंगीक्रियते चेत् उपमितं व्याघ्रादिभिः सामान्य प्रयोगे इति सूत्रेण वा समासः अस्ति। भवाब्धेः तरणम् इति भवाब्धि तरणम्, पुनः भवाब्धि तरणे तरिम् अथवा भवाब्धि तरणस्य तरिम्, एवं
विग्रहः भिन्नः भिन्नः टीकायां प्रोक्तः अस्ति। तरिम् इत्यस्य साधनम् इत्यर्थः। एवं च भवाब्धि तरण साधनम् इति भवाब्धि तरणे तरिम् इत्यस्य अर्थः अस्ति। अत्र कश्चित् प्रश्नः दर्पण व्याख्यायाम् उपस्थापितः अस्ति। तरिम् साधनम्, तरिम् इत्यस्य साधनम् इत्यर्थः। तत्र ते वदन्ति यद्यपि तरन्ति अनया इति व्युत्पत्त्या तरण साधनं तरिपदार्थः, तथापि तद्घटकीभूत तरणस्य सन्निहित पदेनैव लाभात् दुरुक्तिर्माभूत् इति विशेष्य मात्र परतया व्याख्यातम्। अत्र तरि इत्यस्यैव तरण साधनम् इति अर्थः अस्ति, तथापि साधनम् इत्येव अर्थः कुतः? तर्हि भवाब्धि तरणे इत्यत्र तरण शब्दः अस्ति, तर्हि तरणार्थः तेन प्राप्तः, तस्मात् तरि परं तद् यद्यपि तरि इत्यस्य तरण साधनम् इत्यर्थः अस्ति, किन्तु अत्र तरि शब्दः विशेष्य मात्र परः अस्ति। यतोहि कश्चित् नियमः अस्ति, विशिष्टवाचकानां पदानां शति पृथक् विशेषणवाचक पद समवधाने विशेष्य मात्र परत्वम् इति। अत्र तरि शब्दः तरण साधन रूप विशिष्टार्थस्य वाचकः अस्ति, किंतु पुनः अत्र तरणार्थ बोधकं तरण पदम अत्र उपात्तम् अस्ति, अतः तरि शब्दः विशेष्य मात्र परः अस्ति, अर्थात साधन रूपार्थस्य बोधकः अस्ति। तेन भवाब्धि तरण तरण साधनम् इति दुरुक्तिर्न भवति, अपितु भवाब्धि तरण साधनम् इत्येव अर्थः आगच्छति। अत्र तरिम् इत्यस्य साधनम् इत्येव अर्थः अस्ति। केन न्यायेन? तर्हि विशिष्टवाचकानां पदानां सति पृथक् विशेषणवाचक पद समवधाने विशेष्य मात्र परत्वम् इति नियमेन। एकम् उदाहरणं तत्र न्याय सिद्धान्त मुक्तावल्याम् इदं प्रदत्तमस्ति। सकीचकैः मारुतपूर्णरन्ध्रैः। कीचक शब्दः मारुतपूर्णरन्ध्र विशिष्टस्य वेणोः बोधकः अस्ति, पुनः मारुतपूर्णरन्ध्रैः इति विशेषणं प्रदत्तमस्ति, तस्मात् कीचक पदं वेणुमात्र बोधकं भवति इति तत्र उक्तमस्ति। इदं सर्वत्र प्रसिद्धम् अस्ति। तस्मात् भवाब्धि तरणे तरिम् इत्यत्र तरिम् इत्यस्य साधनम् इत्येव अर्थः, न तु तरण साधनम् इत्यर्थः। कुतः? अस्मात् न्यायात्। एवं च भवाब्धि तरणे तरिम् इत्यस्य भवाब्धि तरण साधनम् इत्यर्थः। शेषाशेषार्थ लाभार्थम् अस्य अशेषश्चासौ अर्थः इति अशेषार्थः, शेषस्य अशेषार्थः इति शेषाशेषार्थः। शेषस्य इत्युक्ते भगवतः पतञ्जलेः, तस्य लाभः इति शेषाशेषार्थ लाभः। पुनः शेषाशेषार्थ लाभः अर्थः प्रयोजनं यस्य तत् शेषाशेषार्थ लाभार्थम्। शेष विभूषणं प्रार्थये। शेष विभूषणः कः? तर्हि शेषः अनन्तनागः, भूषणम् अंगासक्ततया भूषण सदृशः यस्य सः शेष विभूषणः शिवः, तेन शेष विभूषणं शिवं प्रार्थये। आदौ भगवतः विष्णोः स्तवनं कृतमस्ति, अतः अनन्तरं शिवस्य स्तवनं करोति। एवं एकम् इदं पद्यम् अस्ति, बहुषु ग्रन्थेषु इदं पद्यं लभ्यते, बहुषु नास्ति, तथापि मया लिखितं। वाग्देवी यस्य जिह्वाग्रे नरी नर्ति सदा मुदा भट्टोजिदीक्षितमहं पितृभ्यं नौमि सिद्धये। अन्वयः अस्ति, सरलार्थः एव अस्ति। वाग्देवी इत्युक्ते सरस्वती, यस्य जिह्वाग्रे सदा मुदा नरी नर्ति तम पितृभ्यं भट्टोजिदीक्षितं सिद्धये अहं
कौण्डभट्टः नौमि। भट्टोजी दीक्षितस्य इदम् अनवर्थं नाम विद्यते इति केषुचित् ग्रन्थेषु एवं अस्य अन्वर्थः प्रतिपादितः अस्ति। भट्टान् इत्युक्ते पंडितान्, उ इत्यस्य अर्थः अस्ति तर्केण जयति इति भट्टोजिः। पंडितान् यः तर्केण जयति सः भट्टोजिः, अथवा भट्टान् उ तर्केण जिनाति पराजयति इति भट्टोजीः। भट्टोजी शब्दः इदन्तः अपि क्वचित् भवति, ईदन्तः अपि क्वचित् भवति। पुनः दीक्षितः अस्ति, दीक्षा संजाता अस्य इति दीक्षितः। भट्टोजिश्चासौ दीक्षितः इति भट्टोजी दीक्षितः, अथवा भट्टोजीश्चासौ दीक्षितः इति भट्टोजी दीक्षितः। इदं तेषाम् अन्वर्थं नाम इति तेषां पाण्डित्यं तथा आसीत्, अतः एवं भूतं तेषां नाम विद्यते। इदं पाणिन्यादि मुनीन् प्रणम्य पितरं रंगोजी भट्टाभिधं द्वैतध्वान्त निवारणादि फलिकां पुंभाव वाग देवताम्। अत्र पाणिन्यादि मुनीन् इत्यत्र बहुवचनम् अस्ति। अन्वयः मया प्रदत्तः अस्ति, ह्यः अस्माभिः चिन्तितः अपि आसीत्। केचन विचाराः टीकादौ प्रदत्ताः सन्ति, तान् अहम् अत्र उपस्थापयामि। पाणिन्यादि मुनीन् इत्यत्र बहुवचनम् अस्ति। कथं बहुवचनं? तर्हि यदि वयं त्रयः मुनयः सन्ति, पाणिनिः, वररुचिः, पुनः पतंजलिः, तर्हि पाणिनिः आदिः ययोः इति विग्रहे समासः क्रियते चेत् द्विवचनं भविष्यति, पाणिन्यादि। पुनः मुनि इत्यनेन साकं समासः क्रियते चेत् पाणिन्यादि मुनि इति पाणिन्यादि मुनि, तस्मात् द्विवचनं स्यात्, बहुवचनं न स्यात्। यतोहि पाणिन्यादि शब्दः द्वयोः वररुचि अथ च पतंजल्योः बोधकः अस्ति। तस्मात् बहुवचनं कथं? तर्हि वैयाकरण सिद्धांत भूषणस्य या रूपाली टिप्पणी अस्ति आचार्याणां मनुदेव भट्टानां, तैः अत्र एवं समाधानं प्रदत्तम् अस्ति। कथं समाधानं? तर्हि पाणिनिश्चासौ आदिश्च इति पाणिन्यादिः, कर्मधारय समासः। पुनः पाणिनिः आदिः ययोः तौ पाणिन्यादि, बहुब्रीहि समासः। ततश्च पाणिन्यादिः इत्यत्र कर्म एकं पदं व्युत्पादनीयं, तत् पाणिनिः पाणिनिश्चासौ आदिः इति पाणिन्यादिः, इदं पाणिनेः बोधकम् अस्ति। पुनः पाणिनिः आदिः ययोः तौ पाणिन्यादि, इदं वररुचि पतंजल्योः बोधकम् अस्ति। ततः परं द्वन्द्वः कर्तव्यः। पाणिन्यादिश्च पाणिन्यादि च इति पाणिन्यादयः। पुनः अत्र पाणिन्यादयश्च ते मुनयः इति पाणिन्यादि मुनयः, पाणिन्यादि मुनीन्, द्वन्द्वः नास्ति, वस्तुतः एकशेषः अस्ति। तस्मात् पाणिन्यादि पदं त्रयाणाम् अपि मुनीनां बोधकम् अस्ति, तस्मात् अत्र बहुवचनं संभवति। एवं च पाणिन्यादि मुनीन् इत्यस्य
पाणिनि बररुचि पतंजलीन त्रीन मुनीन प्रणम्य इत्यर्थः। एकस्यां टीकायाम् एवं प्रोक्तमस्ति पाणिन्यादि इत्यत्र आदि शब्दः सदृशार्थबोधकः अस्ति। तस्मात् पाणिन्यादि मुनीन् इत्यस्य पाणिनि सदृश मुनीन् इत्यर्थः। सादृश्यं केन रूपेण विवक्षितं तर्हि लौकिक वैदिकोभय शब्द प्रतिपादकत्वेन सादृश्यम् अत्र विवक्षितम् अस्ति। लौकिक वैदिकोभय शब्द प्रतिपादकत्वेन सादृश्यं विवक्षितम् अस्ति। इदं च सादृश्यं पाणिनौ अपि वर्तते, बररुचौ अपि वर्तते, पतंजलौ अपि वर्तते। पाणिनेः सादृश्यं पाणिनौ एव कुतः तर्हि यथा उकारस्य सादृश्यम् उकारे अपि अस्माभिः अङ्गीक्रियते तथैव अत्र अस्ति। तस्मात् पाणिन्यादि मुनीन् इत्यस्य अर्थः पाणिनि सदृश मुनीन् इत्यर्थः। पाणिनि सदृशः त्रयः एव मुनयः सन्ति, पाणिनि पतंजलि कात्यायन रूपाः। तस्मात् पाणिन्यादि मुनीन् इत्यत्र आदि शब्दः सदृशार्थकः इति स्वीकृत्य बहुवचनस्य व्युत्पादनं संभवति। पाणिन्यादि मुनीन् प्रणम्य। एवं विचारः अस्ति। पाणिन्यादि मुनीन् प्रणम्य पितरं रंगोजी भट्टाभिधं पुंभाव वागदेवताम् इति पद विषये केनचित् आचार्येण प्रोक्तमासीत्। तत्र समासस्य नानाभेदाः टीकादौ दर्शिताः सन्ति, किन्तु एकः पक्षः उपस्थापितः अस्ति, सः उत्तमः अस्ति। पुंसः भावः पुंभावः, पुनः पुंभावं प्राप्ता इति पुंभाव प्राप्ता, पुंभाव प्राप्ता च सा वागदेवता इति पुंभाव वागदेवता। अत्र प्राप्त पदस्य शाक्पार्थिवादीनां सिद्धये उत्तरपदलोपस्योपसंख्यानम् इति वार्तिकेन लोपः भवति। तस्मात् पुंभाव वागदेवता इत्युक्ते पुरुषस्वरूपा वागदेवता इत्यर्थः अस्ति। एवं अस्य विग्रहः दीपिका व्याख्यायां दीनबन्धु झा महोदयैः प्रणीताया दीपिका व्याख्या अस्ति, तत्र एवं व्याख्यानं प्रदत्तम् अस्ति। द्वैतध्वान्त निवारणादि फलिकाम् इति पदमस्ति। अस्यापि नैके अर्थाः प्रतिपादिताः सन्ति। प्रसिद्धः कश्चित् अर्थः अस्ति, द्वैतं पदार्थानां भेदबुद्धिः, तदेव ध्वान्तम् इति द्वैतध्वान्तं, तस्य निवारणम् एव मुख्यं फलं प्रयोजनं यस्याः सा द्वैतध्वान्त निवारणादि फलिका ताम द्वैतध्वान्त निवारणादि फलिकाम्। अत्र आदिपदेन मोक्षः विवक्षितः अस्ति इति एकस्यां टीकायां लिखितमस्ति। तस्मात् द्वैतध्वान्त निवारणम् अपि करोति, अपि च मोक्षम् अपि प्रददाति। तथा भूता पुंभाव वागदेवता विद्यते। द्वैतध्वान्त निवारण फलिका अथ च मोक्ष फलिका इति द्वैतध्वान्त निवारणादि फलिकाम् इत्यत्र आदिपदेन मोक्षः विवक्षितः इति वैयाकरण सिद्धांत भूषणस्य निरंजनी व्याख्यायां लिखितम् अस्ति। द्वैतध्वान्त निवारणादि फलिका इदं पुंभाव वागदेवतायाः विशेषणम् अस्ति, तच्च पितुः विशेषणम् अस्ति। एवं व्याख्यानं कर्तव्यम् अस्ति। ढुण्ढिम् इत्यस्य गणेशम् इति अर्थः, अथवा इदमपि पितुः विशेषणम् अस्ति, तस्मात् गणेश सदृशम् इति अर्थः विवक्षितः अस्ति।
जे ह्यः येन आचार्येण अथवा येन विदुषा पुंभावागदेवता इति विषये प्रोक्तमासीत् सः अद्य अस्ति वा? आं महोदय अहं पृष्टवान्। तर्हि अधुना ज्ञातम्? सन्तुष्टः सन्तुष्टः सम्यक् सन्तुष्टः। एवम् अस्ति। तर्हि एवं रीत्या कौण्डभट्टानां मंगलपद्यानां व्याख्यानं समाप्तिं गच्छति। अधुना भट्टोजी दीक्षितानां मंगलम् अस्ति। फणि भाषित भाष्याब्धेः शब्दकौस्तुभ उद्धृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते इति। अत्र अस्माभिः इति शेषः अस्ति, तस्मात् अस्माभिः भट्टोजी दीक्षितैः फणिभाषित भाष्याब्धेः शब्दकौस्तुभः इत्युक्ते शब्दकौस्तुभ नामक ग्रंथः उद्धृतः अस्ति। तत्र ये अर्थाः सिद्धान्ताः निर्णीताः सन्ति ते एकवचनमस्ति, तस्मात् निर्णीतः अस्ति। स एव अर्थः इह इत्युक्ते वैयाकरणमतोन्मज्जन कारिकायां संक्षेपेण अर्थात समासेन कथ्यते इत्यर्थः। अस्माभिः फणिभाषित भाष्याब्धेः शब्दकौस्तुभः उद्धृतः अस्ति। इह इत्युक्ते वैयाकरण मतोन्मज्जन कारिकायां तत्र इत्युक्ते शब्दकौस्तुभे ये अर्थाः यः अर्थः निर्णीतः अस्ति स एव अत्र संक्षेपेण कथ्यते। अयम् अर्थः प्रसिद्धः यः अर्थः श्लोकात् आगच्छति। एकस्यां टीकायाम् एवं वर्णितमस्ति। फणिभाषित भाष्याब्धेः इत्यत्र कर्मणि पंचमी विभक्तिः अस्ति। एकं वार्तिकं भवद्भिः पठितं स्यात्। ल्यबलोपे कर्मण्यधिकरणे च इति वार्तिकम् अस्ति। ल्यबलोपे कर्मण्यधिकरणे च ल्यवन्तस्य यत्र लोपः अस्ति अर्थात अश्रूयमाण यत्र ल्यवन्तः अस्ति तस्य कर्मणि अथ च अधिकरणे सप्तमी विभक्तिः भवति। वार्तिकस्य एवम् अर्थः वक्तुं शक्यते। अस्गम्यमान ल्यप् प्रत्यय प्रकृतिभूत धातुपस्थाप्य क्रियायाः अनभिहिते कर्मणि अनभिहिते अधिकरणे च पंचमी विभक्तिः भवति इति वार्तिकार्थः। पीतम्बेरा सही कथः। आं महोदय। किमुदाहरणमस्य वार्तिकस्य? प्रासादात् प्रेक्ष्यते आसनात् प्रेक्ष्यते। तर्हि प्रासादात् प्रेक्ष्यते इत्यस्य कः अर्थः? प्रासादम् आरुह्य प्रेक्ष्यते। प्रेक्ष्यते प्रासादम् आरुह्य प्रेक्ष्यते। आरुह्य इति ल्यवन्तस्य अत्र प्रयोगः अस्ति। अत्र कर्म अस्ति प्रासादः, तत्र पंचमी भवति। प्रासादात् प्रेक्ष्यते तथैव आसनात् प्रेक्ष्यते, अत्र आसने उपविश्य प्रेक्ष्यते इत्यर्थः। तथैव फणिभाषित भाष्याब्धेः इत्यत्र पर्यालोच्य फणिभाषित भाष्याब्धिं
पर्यालोच्य इत्यर्थः। उद्धृतः इत्यस्य च प्रणीतः इत्यर्थः। तस्मात् अस्माभिः भट्टोजीदीक्षितैः फणिभाषित भाष्याब्धिं पर्यालोच्य शब्दकौस्तुभः प्रणीतः, तत्र यः अर्थः सिद्धान्तः निर्णीतः सः एव इह कारिकायां संक्षेपेण कथ्यते, समासेन उच्यते। तत्र विस्तरेण विचारः अस्ति। अत्र स एव सिद्धान्तः संक्षेपेण आचार्येण प्रोक्तः। एवं द्विधा अत्र व्याख्यानमस्ति। फणिभाषित भाष्याब्धेः इत्यत्र फणिना भाषितः इति फणिभाषितः, फणिभाषितश्चासौ भाष्याब्धिश्च इति फणिभाषित भाष्याब्धिः, तस्मात् फणिभाषित भाष्याब्धेः इति अस्ति। फणिपदेन भगवान् पतंजलिः अत्र विवक्षितः अस्ति। अत्र फणिभाषित भाष्याब्धेः इति कथनेन अत्र कारिकासु प्रोक्तानां सिद्धान्तानां प्रामाणिकत्वं सूचितं भवति। तेन समेषां जनानां तत्र प्रवृत्तिः स्यात्। स्वकल्पितत्वं तत्र नास्ति, अपितु आचार्यसम्मतत्वम् अत्र विद्यते। सिद्धान्तेषु आचार्यस्य सम्मतिः अत्र अस्ति। शब्दकौस्तुभः उद्धृतः इति कथनेन अत्र यदि अधिक जिज्ञासा अस्ति चेत् शब्दकौस्तुभः द्रष्टव्यः इति आचार्येण सूचितम्। एवं अस्य पद्यस्य व्याख्यानम् अस्ति। अत्र केनचित् वक्तुं शक्यते यत् अत्र इदं तु मङ्गलपद्यम् अस्ति, किन्तु अत्र तु तथा नमस्कारादिकं किमपि नास्ति, तर्हि कथमिदं मङ्गलम्? तर्हि फणि नामोच्चारणम् अपि मङ्गलजनकम् अस्ति। अतः फणि नामोच्चारणेनैव अत्र मङ्गलं सूचितं भवति। पुनः त्रिविधम् एव मङ्गलम् इति कश्चित् तथा गणना नास्ति। सामान्येन तदुच्यते, अन्येपि मङ्गलस्य भेदाः भवितुम् अर्हन्ति। यत्र नमस्कारादिकं नास्ति तदपि मङ्गलं भवति। यथा अथ शब्दानुशासनम्, अत्र नमस्कारात्मकं वा एवं किमपि नास्ति, तथापि तत्र अथ पदम् उच्चारणेन मङ्गलं जनयति। तथैव अत्र फणिपदम् अस्ति, फणिपदस्य उच्चारणेन मङ्गलं भवति। तस्मात् इदं मङ्गलम् अस्ति। एवं मङ्गलस्य भट्टोजीदीक्षितेन प्रोक्तस्य अर्थः अस्ति। यदा वयं मङ्गलं पठामः तर्हि मङ्गले आचार्येण इदम् अवश्यं वक्तव्यं। किं तर्हि सम्बन्धचतुष्टयस्य निरूपणम् अवश्यं कर्तव्यम्। सम्बन्धचतुष्टयं किम् अस्ति? सैकतः कारिका एका प्रसिद्धा, सा केनापि वक्तुं शक्यते वा? अधिकारी विषयः सम्बन्धः प्रयोजनं। तर्हि एतत् चतुष्टयम् अवश्यं वक्तव्यम्। तर्हि अत्र अस्य ग्रन्थस्य अधिकारी कः अस्ति, विषयः कः अस्ति, प्रयोजनं किम् अस्ति, पुनः सम्बन्धः कः अस्ति इति अवश्यं वक्तव्यम्। तर्हि
वैयाकरण सिद्धान्ताः एव अत्र विषयाः सन्ति। एकवचने अपि वक्तुं शक्यते वैयाकरण सिद्धान्तः एव अत्र विषयः अस्ति। अधिकारी कः तर्हि तज्जिज्ञासुः अत्र अधिकारी अस्ति। प्रयोजनं किं तर्हि वैयाकरण सिद्धांत ज्ञानं प्रयोजनम् अस्ति। संबंधः कः तर्हि संबंधः नाना प्रकारकः भवति। यथा ग्रंथ विषययोः मध्ये कः संबंधः तर्हि प्रतिपाद्य प्रतिपादक संबंधः। पुनः अधिकारी विषययोः मध्ये कः संबंधः तर्हि बोध्य बोधक भाव संबंधः एवं संबंधः अस्ति। अधुना संबंध अनुबंधः कुतः उच्यते? अनुबंध कथनस्य किं फलम्? तर्हि अनुबंध ज्ञानेन इदं मया पठनीयं वा अथवा न पठनीयम् इति निर्णयः भवति। पश्यन्तु, अनुबंधस्य लक्षणमस्ति प्रवृत्ति प्रयोजक ज्ञान विषयत्वम्। प्रवृत्ति प्रयोजक ज्ञान विषयत्वम् अनुबंधत्वम्। प्रवृत्ति प्रयोजकं ज्ञानं किम् अस्ति तर्हि ये भूषणसारं पठितवन्तः अत्र ये आचार्याः सन्ति ते जानन्ति। तत्र ज्ञानत्रयं प्रवृत्ति प्रयोजकम् अस्ति। इदं मत्कृति साध्यम्, इदं मदिष्ट साधनं, पुनः इदं बलवद अनिष्टाननुबन्धी च। तर्हि इदं तृतीयं त्यजामः। तर्हि ज्ञानद्वयं प्रवृत्ति प्रयोजकं भवति। इदं मत्कृति साध्यम् अथ च इदं मदिष्ट साधनम्। तत्र इदं मत्कृति साध्यम् यः वैयाकरण भूषण सारं पठितुम् इच्छति सः अधिकारी अस्ति। तस्य लक्षणं किम् अस्ति तर्हि अधीत सिद्धांत कौमुद्यादिः अधिकारी अस्ति। येन सिद्धांत कौमुद्यादयाः ग्रंथाः पठिताः सन्ति तथा भूतः जिज्ञासुः अत्र अधिकारी अस्ति। तस्मात् वैयाकरण भूषण साराध्ययनं मत्कृति साध्यम्। इदं ज्ञानम् अधिकारी ज्ञानेन भवति। यदा अस्माभिः प्रोक्तं येन सिद्धांत कौमुदी पठिता अस्ति तथा भूतः यः जिज्ञासुः अस्ति सः अधिकारी अस्ति इति यदा प्रोक्तं तर्हि येन सिद्धांत कौमुदी पठिता तस्य इदं ज्ञानं भवति। वैयाकरण भूषण साराध्ययनं मत्कृति साध्यम्। तर्हि प्रवृत्ति प्रयोजकं ज्ञानं किं भवति? इदं मत्कृति साध्यम्। इदं मत्कृति साध्यम् इति ज्ञानं यदा भवति तदा एव अस्माकं कस्मिंश्चित् कार्ये प्रवृत्तिः भवति। यथा घटानयने भोजनकरणे अस्माकं प्रवृत्तिः भवति, किन्तु चन्द्रानयने कस्यापि प्रवृत्तिः न भवति। यतोहि चन्द्रानयनं मत्कृति साध्यम् इति ज्ञानं कस्यापि नास्ति। इदं ज्ञानम् अस्माकं नैव भवति। तस्मात् चन्द्रानयनं कृति साध्यं नास्ति। अतः कस्यापि जनस्य चन्द्रानयने प्रवृत्तिः न भवति। तस्मात् अधिकारी ज्ञानेन इदं मत्कृति साध्यम् इत्याकारकं ज्ञानं भवति। तेन यस्य जनस्य इदं ज्ञानं जातं भूषण साराध्ययनं मत्कृति साध्यम्
तस्य जनस्य भूषणसाराध्ययने प्रवृत्तिः भवति। यस्य च इदं ज्ञानं न जातं येन सिद्धान्तकौमुदी नैव पठिता लघुकौमुदी अपि नैव पठिता सा तस्य इदं ज्ञानं भविष्यति। वैयाकरणभूषणसाराध्ययनं मत्कृते साध्यं नास्ति। अतः तस्य जनस्य अस्य ग्रन्थस्य अध्ययने प्रवृत्तिः न भविष्यति। यस्य च वैयाकरणभूषणसाराध्ययनं मत्कृते साध्यम् इति ज्ञानं भवति तस्य अत्र अध्ययने प्रवृत्तिः भविष्यति। अतः अधिकारी ज्ञानेन इदं मत्कृते साध्यम् इत्याकारकं ज्ञानम् उत्पद्यते। ततश्च तस्य तस्य जनस्य तत्तद् ग्रन्थाध्ययने प्रवृत्तिः भवति। विषयज्ञानेन इदं मदिष्ट साधनम् इत्याकारकं ज्ञानं भवति। अस्य ग्रन्थस्य विषयः अस्ति वैयाकरण सिद्धान्तः। तर्हि यस्य जनस्य मनसि इदमस्ति यत् वैयाकरण सिद्धान्त विषयाणां ज्ञानं मदिष्ट साधनम् अस्ति, तस्य जनस्य अत्र प्रवृत्तिः भविष्यति। यः वैयाकरण सिद्धान्तान् ज्ञातुं नेच्छति, अन्यान् सिद्धान्तान् ज्ञातुम् इच्छति, वेदांत सिद्धान्तान् ज्ञातुम् इच्छति, न्याय सिद्धान्तान् ज्ञातुम् इच्छति, व्याकरण सिद्धान्तान् ज्ञातुं नेच्छति, तस्य जनस्य अत्र प्रवृत्तिः न भविष्यति। तस्मात् अधिकारी ज्ञानेन इदं मत्कृते साध्यम् इत्याकारकं ज्ञानं भवति। विषय ज्ञानेन इदं मदिष्ट साधनम् इत्याकारकं ज्ञानं भवति। तस्मात् तद्ज्ञानानन्तरं जनानाम् एतेषां ग्रन्थानाम् अध्ययने प्रवृत्तिः भवति। पुनः प्रयोजनज्ञानेन, तर्हि यदि विषयेण सह प्रयोजनस्य वैयाकरण सिद्धांत ज्ञानं प्रयोजनम् अस्ति, तर्हि अस्मिन् ग्रन्थे यदि ग्रन्थस्य विषयेण सह प्रतिपाद्य, क्षम्यतां, यदि वैयाकरण भूषण सारं पठित्वा यदि वैयाकरण सिद्धान्तानां ज्ञानं न भवति चेत् इदं मदिष्ट साधनम् इति ज्ञानं न भविष्यति। तस्मात् प्रयोजनं यदा उच्यते तदानीमपि इदं मदिष्ट साधनम् इत्याकारकं ज्ञानं भवति। पुनः संबंध ज्ञानेनापि इदं मदिष्ट साधनम् इत्याकारकं ज्ञानं भवति। ततश्च अधिकारी ज्ञानेन किं ज्ञानम् उत्पद्यते? इदं मत्कृते साध्यम् इति ज्ञानम् उत्पद्यते। विषय ज्ञानेन, प्रयोजन ज्ञानेन, संबंध ज्ञानेन च इदं मदिष्ट साधनम् इत्याकारकं ज्ञानम् उत्पद्यते। तस्मात् यदा यस्य कस्यापि जनस्य इदं मत्कृते साध्यम् इत्याकारकं ज्ञानं भवति, इदं मदिष्ट साधनम् इत्याकारकं च ज्ञानं भवति, तस्यैव जनस्य तत्तत् कार्ये प्रवृत्तिः भवति। अतः अनुबन्धानां निरूपणं किमर्थं क्रियते? जनानाम् अस्य ग्रन्थस्य अध्ययने प्रवृत्तिः भवेत् इति सूचयितुम् अनुबन्धानां निरूपणं मंगले अवश्यं कर्तव्यमस्ति। अस्माभिः मंगलं पठितम् अस्ति, तेन इदं सूचितमस्ति। अत्र वैयाकरणसिद्धान्तः विषयः अस्ति, तज्जिज्ञासुः अधिकारी अस्ति, वैयाकरणसिद्धान्तज्ञानं प्रयोजनमस्ति, प्रतिपाद्य प्रतिपादक भावः संबंधः अस्ति। एवं अत्र निरूपणम् अस्ति। अत्र अस्य ग्रन्थस्य अवतरणम् अत्र प्रदत्तम् अस्ति। कौण्डभट्टाः लिखन्ति, प्रारीप्सित प्रतिबन्धकोपशमनाय कृतं
फणिस्मरण रूपम मंगलम शिष्य शिक्षार्थम निबधनन चिकीर्षितम प्रति जानीते। प्रारीप्सित प्रतिबंधकोपशमनाय, प्रारीप्सितः यः ग्रन्थः अस्ति तत्र ये प्रतिबंधकाः विघ्नाः सन्ति तेषाम् उपशमनाय फणिस्मरण रूपम मंगलम कृतमस्ति। तच्च मंगलम किमर्थं ग्रन्थे लिखितं तर्हि शिष्य शिक्षार्थं लिखितम् अस्ति। अनेन इदं सूचितं अत्र पश्यन्तु, प्रारीप्सित प्रतिबंधकोपशमनाय, एतेन इदं सूचितं मंगलं विघ्नध्वंसं प्रति कारणम् अस्ति इति सूचितं, न तु समाप्तिं प्रति। कौण्डभट्टाः अपि इदमेव स्वीकुर्वन्ति यत् मंगलं विघ्नध्वंसं प्रति कारणम् अस्ति, समाप्तिं प्रति कारणं नास्ति। समाप्तिं प्रति किं कारणम् अस्ति तर्हि बुद्धि प्रतिभादि कारणकलापः एव कारणम् अस्ति। उद्धृतः इति अत्र अस्माभिः इति शेषः, अस्माभिः भट्टोजी दीक्षितैः उद्धृतः। भाष्याब्धेः शब्दकौस्तुभः उद्धृतः इत्युक्तेस्तु शब्दकौस्तुभोक्तानाम् अर्थानाम् आधुनिकोत्प्रेक्षितत्व निरासाय। भाष्याब्धेः शब्दकौस्तुभः उद्धृतः इत्यनेन इदं सूचितम्। अत्र वैयाकरणमतोनुमज्जनकारिकायां ये सिद्धान्ताः वर्णिताः सन्ति ते आधुनिकानां न सन्ति, स्वयं कल्पिताः अपि न सन्ति, अपितु भाष्यसम्मताः सन्ति। अन्यथा तन्मूलकस्य अस्य ग्रन्थस्य आधुनिकोत्प्रेक्षितत्वसारत्वापत्तौ पाणिनीयानाम् अनुपादेयतापत्तेः स्यात्। यदि आधुनिकानाम् अत्र सिद्धान्ताः स्युः तर्हि पाणिनीयानां कृते अस्य ग्रन्थस्य वैयर्थ्यं स्यात्। तथा न भवेत्, अतः इदं पदम् अत्र प्रदत्तमस्ति। तत्र निर्णीतः इत्युक्तिः इतोप्यधिकं जिज्ञासुभिः शब्दकौस्तुभे द्रष्टव्यम् इति ध्वनयितुम्। एवं मंगलस्य विचारः अस्ति। सम्प्रति अधुना किम् अत्र अद्यावधि अस्माभिः यत् पठितं मंगल विषये, तत्र यदि कस्यचित् संशयः अस्ति चेत् अथवा कश्चित् प्रश्नः अस्ति अथवा किमपि मतम् अस्ति तर्हि तेन वक्तुं शक्यते। उच्यताम्। आचार्यपादः तत्र शब्दकौस्तुभ इति शब्दात् यत् इति शब्दे इत्यस्मिन् शब्दे कौस्तुभ इति पदं विद्यते, कौस्तुभ इति शब्दः विद्यते। किम् एतदपि मंगलं भवति वा? यथा कौस्तुभम् इति शब्दात् अहं तु विष्णुं स्मरामि। वस्तुतः कौस्तुभः तु मणिः अस्ति, मणिः, कौस्तुभ मणिः अस्ति, तस्मात् तद् विष्णुवाचकं नास्ति। विष्णुवाचकं नास्ति, परन्तु विष्णोः वक्षसि विद्यते। तर्हि तथा यदि इष्टमस्ति चेत् कथने कोऽपि क्लेशः नास्ति, वक्तुं शक्यते। फणिपदं फणिस्मरणम् अवश्यं मङ्गलसूचकम् अस्ति, तथापि यदि कस्यचित् भावः अस्ति तर्हि तेन तथा उच्यते, तर्हि काचित् हानिः नास्ति। अन्यः अन्यः कः प्रश्नः भवति यत् पूर्वम् उक्तं द्वैतध्वान्त निवारणादि फलिकां, तत्र ध्वान्त इति पदेन विपक्षमतं प्रति किम् अरुचि प्रकाशिता अथवा विरोधिता प्रकाशिता? न, ध्वान्तम् इत्यस्य अन्धकारः इत्यर्थः। द्वैतं
अंधकार रूपम अस्ति, अज्ञान रूपम अस्ति इति सूचितम् अस्ति। तस्मात् द्वैत मते अरुचिः दर्शिता अस्ति। द्वैत रूपम यद् अज्ञानम् अस्ति तस्य निवारणम् अस्माभिः कर्तव्यम्। भट्टो इयं च वाग्देवता द्वैतध्वान्त निवारण फलिका अस्ति। द्वैत रूपम यद् अज्ञानम् अस्ति तस्य निवारणम् अनया देवतया क्रियते। अस्तु, श्रवणीयं श्रवणीयम्। अन्यस्य कस्यचित् वक्तव्यम्? उच्यताम् उच्यताम्। अस्तु, तर्हि एवं रीत्या मया मंगल विषये यथामति प्रतिपादितम्। कुत्रचित् प्रमादात् दोषः भवितुमर्हति चेत् सः दोषः अवश्यं सूचनीयः। मनुष्यस्य स्वभावः अस्ति भ्रमादिकं सम्भवति। अत्र इतः परं विषयः आगच्छति। धात्वर्थ विचारः अत्र अस्ति। धातूनाम् अर्थ विषये विविधानि मतानि सन्ति। प्राचीन वैयाकरणानां यद् मतमस्ति तत् प्रसिद्धमस्ति। फलम् अथ च व्यापारः धात्वर्थः अस्ति इति प्राचीनानां वैयाकरणानां मतमस्ति। इदं नव्यानां मीमांसकानामपि इदम् अभिमतमस्ति। पुनः नव्यानां नैयायिकानाम् अपि इदं सम्मतम् अस्ति। प्राचीनानां नैयायिकानां मते व्यापारः एव धात्वर्थः अस्ति। फलं तेषां मते धातूनाम् अर्थः न भवति। फलं तु तेषां मते कर्म प्रत्ययस्य अर्थः भवति इति प्राचीनानां नैयायिकानां मतमस्ति। मीमांसकेषु प्रसिद्धं मतम् इदमस्ति। फलम् एव धात्वर्थः अस्ति, व्यापारः प्रत्ययार्थः अस्ति, आख्यातार्थः अस्ति इति मीमांसकानां मतमस्ति। पुनः नव्य वैयाकरणानां विशिष्ट शक्तिवादः अस्ति। फल विशिष्ट व्यापारः, व्यापार विशिष्ट फलं च धात्वर्थः। एवं साकल्येन अत्र चत्वारि मतानि सन्ति। एकं फलं धात्वर्थः, एकं मतमस्ति व्यापारः धात्वर्थः, अपरं मतमस्ति फलं व्यापारश्च धात्वर्थः, पुनः अपरं मतमस्ति फल विशिष्ट व्यापारः व्यापार विशिष्ट फलञ्च धात्वर्थः। एवं चत्वारि एव मतानि सन्ति। तत्र कस्य किं मतम् इति वयं सोमवासरात् पठामः। भवन्तः विचिन्त्य आगच्छन्तु। अस्तु तर्हि उच्यताम्। न श्रूयते आचार्य। अधुना श्रूयते भवतां? उच्यताम्। महोदय, अहं मुरलीधरः अस्मि। मम सुतः श्रीकान्तः, तस्य उपनयनम् आगामि मार्च् मासे भविष्यति। तदर्थम् अकस्मात् ह्यः बहिः गन्तव्यम् आसीत्। अतः सूचना न दातुं शक्यते स्म।
कृपया क्षम्यताम् महोदय। इतः परं कस्मै सूचना दातव्या यदि भवद्भिः ईमेल आईडी काचित् प्राप्ता स्यात् यया सूचना प्रदीयते तत्रैव मेल कर्तुं शक्नुवन्ति भवन्तः। ईमेल आईडी अस्ति तत्र मेल कुर्वन्तु चेत् सूचना ज्ञाता भवति। येन सूचना भवतः मेल मध्ये गच्छति तत्रैव कृपया लिखन्तु चेत् ज्ञातं भवति। अस्तु, ईमेल मध्ये गत्वा तत्र सूचना दातव्या। अस्तु महोदय, क्षम्यताम्। चिन्ता नास्ति, कार्यम् अस्ति चेत् वयम् अनन्तरं एडिट इत्यादिकं कृत्वा परं यदि सम्भवति चेत् सर्वेभ्यः प्रेषयामः। यतोहि अकस्मात् एव बहिः गन्तव्यम् आसीत्। तदर्थमेव भागं कक्षायां स्वीकर्तुं न शक्यते स्म। चिन्ता नास्ति, चिन्ता नास्ति। अस्तु, तर्हि वयम् अत्रैव विरमामः। आचार्य। उच्यते। आचार्य, भवतां तु बहुभ्यः व्याख्यानेभ्यः विषयाः उद्धृत्य अपेक्षिताः अत्र सङ्कलिताः इति महान् उपकारः वर्तते आचार्य। एतेषां प्राप्तिः कथं वा भवेत्? यतोहि महता यत्नेन भवद्भिः साधिताः इमे, यमपि उपकृताः भवेम अग्रे अध्ययने। यद्यपि ये ग्रन्थाः सन्ति ते प्रायः ग्रन्थानां न, पीपीटी यत्किञ्चित् भवद्भिः निर्मितं, पीपीटी वयं मेल मध्ये सर्वेभ्यः प्रेषयामः। उपकृताः। यदि तदपेक्षितं तर्हि वयं प्रेषयामः। भवत्याः मेल संख्या विभागे स्यात् वयं प्रेषयामः। नूनम् उपकृता अस्मि आचार्य, धन्यवादः। अहमपि आचार्यः उपकृता भविष्यामि यदि वयं इष्यते सर्वेभ्यः प्रेषयामः, सर्वेभ्यः प्रेषयामः। धन्यवादः, धन्यवादः। नमः सर्वेभ्यः। हरिः ओम। शान्ति शान्ति शान्तिः। हरिः ओम तत्सत्। श्रीरामकृष्णार्पणमस्तु। तर्हि विरमामः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। शारदां प्रणमाम्यहम्।